यातपदयानो रुद्रमृडया याते रुद्रशिवातनोरतोरापापकाशिनी तयानस्तनवासन्तमया गिरिशन्तापिचाकशैः रामिषं गिरिशन्तहस्ते बिभर्षस्तले शिवान् गिरित्रतान् कुरुमायिगुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाक्षावदामसि यथानः सर्वमिद्यगत यष्मकं सुमनासत् अद्य वोचति भक्ता प्रथमोदयेभ्यो विषय अहीकश्च सर्वान् जन्मयन् सर्वाश्रयातु तान्यः असव्यस्ताम्रो अरुणोतमग्रः सुमङ्गलः ये चेमाकुं रुद्रा अभितो दिक्षुश्रिया सहस्रो वैशाम्येणीमहे असव्यो सर्वतीनग्रीवो विलोदितः तुलैनं गोपादुषन्नदुषन्नुतः आज्ञः तुलैनं विश्वाभूताचतुष्टोदयाविनः नमो अस्तुनीनग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य चत्वारो हन्तेभ्यो करं नमः नमञ्चधन्वनस्तु मुभयोराज्ञयोजास्ते हस्तैषवपराता भगवो अवृत्यधनुस्वकं सहस्राशिषुदे श्रिये शीर्षल्यानामुखाश्वोरः सुमना भव नित्यं धनुप्रवृत्तिनो विशल्यो बाणवागुन्धरा अनेशेषव आहुरस्य सङ्गरिः ज्ञाते हेतुर्मे दुष्टमस्ते भोवते धनुः तयास्मान् विश्वदस्त्वमेक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादाय विष्णवे बाभ्यामुदते नमो बाहुभ्यां तव तन्मने मयिते तन्मनो येतिरस्मान् रक्तविश्वदः अगोदेशविस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीशङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमदे पथीनां पतये नमो नमो बभ्रजाय विख्यातिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने कृष्णानां पतये नमो नमो भगवत्सिकेते जगतां पतये नमो नमो रुद्रायादिने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्तुपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भुवन्तये वायुवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते भक्तीनां पतये नमो नमः कृष्णनीताय तावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः प्रभुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने श्रीमदेवस्सराणां पतये नमो नमो पञ्चते परिपञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः शिलाविभ्योदिकागं सभ्योमष्टदां पतये नमो नमो शिखभ्यो रक्तञ्चरभ्यः प्रगन्तानां पतये नमो नमः श्मीषिणे गिरिचराय कुलञ्चानां पतये नमो नमः शिमभ्यो दिव्यश्च वो नमो नमः तन्वानेभ्यः प्रजदानेभ्यश्च वो नमो नमः यक्षभ्यो विद्यभ्यश्च वो नमो नमः सभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः सभभ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठभ्यो गावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विघ्नेभ्यश्च वो नमो नमः गणाभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाभ्यश्च वो नमो नमो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः निषिभ्यो गन्धर्वभ्यश्च वो नमो नमो मृगयभ्यः शनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च निगण्ठाय च नमः कवर्धिने च विपुत्रकेशाय च नमः सहस्राक्षाय च विपुतन्वने च नमो गिरिशाय च विशिक्षाय च नमो मेढुष्णमाय चेषुमते च नमो ऋस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आश्रयेशाधिराय च नमः शीघ्र्याय च शीघ्र्याय नमः पुण्याय लावस्रन्याय च नमः स्रोतस्य
च द्वीव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो च कन्याय च बुद्ध्याय च नमः सोऽप्याय च वासर्याय च नमो याम्याय च क्षेम्याय च नमो प्रवर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रदेशवाय च नमः आशुषेणाय च अश्रुताय च नमः शूराय च अविन्दते च नमो वर्मिणे च मरुतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दुष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च श्रुतवे च नमः शीष्णे च वेदायुधिने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः रूप्याय च रट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्याय च अर्प्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वासुदाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः तीर्थ्याय च भूल्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय च उत्तरणाय च नमः कार्याय च राज्याय च नमः शिष्याय च हेन्याय च नमः श्रीकट्याय च प्रवाद्याय च नमः हिरण्याय च प्रवत्याय च नमः किंजलाय च क्षेणाय च नमः कपर्णे च पुलस्तये च नमो गोच्याय च कृत्याय च नमः तल्प्याय च गेक्याय च नमः काट्याय च परेष्ठाय च नमो अर्धर्याय च कृपेष्ठाय च नमः पार्वुसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च वरप्याय च नमः ऊर्म्याय च सूर्याय च नमः कर्ण्याय च वर्णशब्द्याय च नमो प्रक्रमाणाय च विघ्नवे च नमः किरवे च प्रकिरवे च नमो किरिकेभ्यो देवानागुमृतयेभ्यो नमो विक्षेणकेभ्यो नमो विजनिपत्येभ्यो नमः निहतेभ्यो नमः निपत्येभ्यः प्रापेन्द्रसत्पदे गणितनीलोहिता येषाम् पुरुषाणाम् येषाम् पशूनामाधेर्मा रोमो येषाम् सिञ्जनाममद राते रुद्रशिवा तनो शिवा विश्वाह वेशजे शिवा रुद्रस्य वेशजे दयानो मृणजीवसे इमागुम् रुद्राय तपसे कवर्तिने क्षयद्वीराय प्रदामहे मयम् यदा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातरम् नो रुद्रोतनो मयस्पदे क्षयद्वीराय नमसा विधेमते यच्चन्द्रयोश्चमुदाये विलासदश्यामृतवृद्धप्रणीतौ मानो महानमृतमानो अर्भगन्मानौक्षन्तमृतमानौक्षितम् मानो वयेत्पितरम् मोदमातरम् प्रियामानस्तनवोर्द्ररीशा मानस्तोकेतन एमानायुषमानो कोशमानो श्रेष्ठीशः प्रियान्मानो द्रवामितोपतीरविश्वन्तो नमसा विधेमते आरात्ते गोघ्रमतपूर्षग्ने क्षयद्वीराय सुम्नमस्मेते अस्तो रक्षा च नो हरिदेव शर्म इत्यर्पितः स्तुहेश्वरम् रक्तम् युवानम् मृगन्नदेववाक्तमग्रम् राजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्योगन्तुसेनाः परिणो रुद्रस्य हेतिर्वृणत्व परित्येषस्य कर्मजनकायोः अवस्थिरा भगवद्यस्तनश्वमेतस्तोकाय तनयायुणय मेरुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षाय तन्विताय कृत्तिम् मधानाय विनाकम्बिप्रदाकरि विकीर्तविलो इत नमस्ते अस्तु भगवः यास्ते सहस्रकम् एतयोनि नमस्तन्योपन्तताः सहस्राणि सहस्रदाबाहुवोस्तव एतयः सहसामीशानो भगवः प्राचीनामुदाग्रे सहस्राणि सहस्रजो ये युगाभिभूम्यान् एषागुम् सहस्रयोजने वदन्वाजन्मदे अस्मिन्मात्रन्तरिक्षे भवादि नीलग्रीवा श्रीकण्ठाः सर्वादाक्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुम् रुद्रावश्रिताः ये वृक्षे स्वस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामपयोयो श्रीकाशप्रवर्तिनः ये अन्येषु विविध्यम् दिवात्रेषु प्रदोषणाय हे पताम्बरक्षयैलपदायुधा हे तीर्थानि प्रचरन्ति श्रावन्तो निषङ्गिणः या एतावन्तश्च भूयागुन्दश्च दिशो रुद्राविदस्थिरे येषागुम् सहस्रयोजने वदन्वाजन्मसे नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिव्येषावन्नम् वातो वर्षमिषवस्त्रेभ्यो दश प्राचेदशदक्षिणा दश प्रतीदशोदे चेदशोर्द्वास्तेभ्यो नमस्ते नो वृणयन्तु तेयम् विष्णोश्च नो ते स्थितम् भोजम् वेदयामि
सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रस्तन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो एष रुद्रस्तस्मै रुद्राय नमोऽस्तु तद्रुद्राय प्रचेतसे मेघस्तमाय दुर्गसे भोजे मशन्तमं कृते रुद्राय नमोऽस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेन्द्रामृतोऽनुश्रीयमामृतात् एष ते रुद्रभागस्तं विश्वस्वदेनावसेन परो मूलजगोतिजगतसर्वाविनाकस्तकृतिवासाः रुद्रं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये उमापदये वृषपदये नमो नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवेद्भवेनातिभवेद्भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वगोत्रमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अष्टरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तुसदाशिवो रुद्रो अर्णव्यो अप्सुयोषधेशयो रुद्रो विश्वाभुवनाग्रे तस्मै रुद्राय नमोऽस्तु यस्मात् परम्ना परमस्ति किञ्चित् यस्मान्नानीयो नद्यायोऽस्ति कश्चित् रक्षैवस्तब्दोऽधिविदिष्टस्ते कस्ते नेदं पूर्णं पुरुषेण सर्वम् नमोऽस्तु यस्विषुसुगन्धायो विश्वस्य क्षयदिवेशजस्य यक्षामहेशो मनसाय रुद्रं नमो हृदेवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशोऽयं शिवाभिमर्शनः एते सहस्रमयितं पाशा मृत्योमत्याय हन्तवे यज्ञस्य मायया सर्वा नमयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः येनान्येनाप्यायस्व सदा शिवम् सजोषयमावर्धन्तवाङ्गिरः द्युम्नैव वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे बाणश्च मे ध्यानश्च मे सुश्च मे चित्तम् च महाधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलश्च महोजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे धनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगमनि च मे शरीराणि च मे येषं च महाधिपत्यं च ॐ शान्ति शान्ति शान्तिः हर नमः पार्वतीपतये हर हर महादेव वामदेवाय कृष्णां समर्पयामि ज्येष्ठाय विधिवत्तं समर्पयामि श्रेष्ठाय कालांचि वृन्दं समर्पयामि कलविकरणांचि जलाक्षुतां समर्पयामि फलाय नमः धूपमाग्रामयामि परमप्रमदाय नमः दीपं समर्पयामि सर्वभूतदमनाय नमः नैवेद्यास्ते पूर्ववैश्वा ॐ देवस्य स्वागवेदं प्रदवे तनोर्वाहुभ्यां रोताभ्यां पुरतस्ताविता कण्ठनाडी कीलकर्णे पदार्थमृताम्बूलकनका अमृतान्नमहानैवेद्यं निवेदयामि अमृतो वत्सलवति स्वाहा ॐ प्राणाय स्वामपानाय स्वां ज्ञानाय स्वामदानाय स्वाहा ॐ तमानाय स्वां देवेभ्य स्वाहा ॐ ह्रीं ॐ नमः शिवाय ॐ दुर्गायै नमः महानैवेद्यं निवेदयामि पानीयं समर्पयामि अमृताभिदानमधि नैवेद्यं विसर्जयामि ॐ मनोन्मनाय नमः ताम्बूलं समर्पयामि योगिनाय नमः श्रियं वयो मोदकगृभ्यो दधाति श्रियं
रुद्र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 रु
संध्यावर्तञ्चमाडली बृहती करवीराणि त्रिकोणपुष्पाणि दार्शयेत् ओम भवं देवं तर्पयामि सर्वं देवं तर्पयामि ईशानं देवं तर्पयामि पशुपतिं देवं तर्पयामि उग्रं देवं तर्पयामि रुद्रं देवं तर्पयामि भीमं देवं तर्पयामि महान्तं देवं तर्पयामि भवस्य देवस्य पत्नीं तर्पयामि सर्वस्य देवस्य पत्नीं तर्पयामि ईशानस्य देवस्य पत्नीं तर्पयामि पशुपतेर्देवस्य पत्नीं तर्पयामि उग्रस्य देवस्य पत्नीं तर्पयामि रुद्रस्य देवस्य पत्नीं तर्पयामि भीमस्य देवस्य पत्नीं तर्पयामि महातो देवस्य पत्नीं तर्पयामि सर्वेभ्यः सर्वशरीरेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे सदाशिवो स्वामिन् सर्वजगन्नाथाय यावत्पूजावसानकं वर्तुं विभावेनाभ्येऽस्मिन् सन्निधिं कुरु।